स्वागतमस्ति तत्र भवतां सर्वेषां ईपीजी पाठशालायाम्। अहं डॉक्टर सुधांशुभूषण पंडा अत्र श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठे धर्मशास्त्र विभागे सहाचार्य रूपेण कार्यरतो अस्मि। अद्य वयं ईपीजी पाठशाला मध्ये धार्मिक परंपरा ज्ञानञ्च इति विषयम् आधारीकृत्य पाठं पठिष्यामः। अस्मिन् पाठे बिन्दुद्वयं वर्तते। तौ भवतः धार्मिक परंपरायां योजकानि तत्त्वानि, धार्मिक परंपरा योजकेषु तत्त्वेषु संस्काराः, आत्मगुणाश्च। तत्र मानव जीवनम् अनुपमं भवति। विचित्रेऽस्मिन् संसारे मानवः स्वबुद्धिबलेन धर्मबलेन च इतर प्राणिभ्यः भिन्नः भवति। मानवस्य अंतर्निहित गुणः तस्य विद्या सामग्रिक रूपेण तस्य सामाजिक जीवनञ्च प्रभावयति। समस्तानां चलन पतन सर्पणानाम् आयत्ताधीनं जीवनं भवति। वस्तुतः स्वाचार द्वारा शोभनम् अशोभनं वा इति रूपेण प्रतिभाति। कमपि जनं तस्य आचारः शोभनं करोति, स एव आचारः अशोभन कारणात् अशोभनम् एव उच्यते। अतः विभिन्नेषु ग्रंथेषु धार्मिक परंपरायाम् आचारः परमो धर्मः, आचारहीनं न पुनन्ति वेदः इत्येवं प्रकारेण वचनानि स्मर्यन्ते। अतः आचार विषय की चर्चा विधातव्या। आचारः आंग उपसर्गात् चर धातोः घञ् प्रत्यये कृते आचार शब्दो निष्पद्यते। आचार शब्दस्य कृते आंग्ल भाषायां कंडक्ट, बिहेवियर च इति शब्दो व्यवह्रियेते। वस्तुतः आचारः मानवस्य चरित्रं, चरणम्, आचरणं, व्यवहारं वा द्योतयति। अस्मिन्नेव विषये भारतीय धार्मिक परंपरायां बह्वीः चर्चाः दृश्यन्ते। वर्णानाम् आचरणं वर्णाचाराः, आश्रमाणाञ्च आचारः आश्रमाचारपदेनापि अभिधीयन्ते। उदाहरणार्थं ब्राह्मणस्य मद्यपानं निषिद्धम्, अध्ययनाध्यापनादिकं कर्तव्यम् इत्यादिकं ब्राह्मणस्य वर्णाचाराः। तथैवापि देशरक्षा देशशासनादिकं क्षत्रियस्य, कृषि गोरक्षा वाणिज्यं च वैश्यस्य वर्णाचाराः भवन्ति। अनेनैव प्रकारेण गृहस्थाश्रमे तिष्ठन् पंचमहायज्ञसाधनम्, अतिथिसत्कारः, परिवारजनानां रक्षा इत्यादिकं गृहस्थस्य आचाराः भवन्ति। गुरुसेवा, भिक्षाटनं, समिधादानं, गुरुसत्कारात् विद्याध्ययनादिकं ब्रह्मचारिणः आचारत्वेन गृह्यन्ते। वानप्रस्थस्य कृते वन्याहारेण जीवनयापनम्, अफालकृष्टम्, अग्राम्यभोजनग्रहणं प्रभृतिकञ्च वानप्रस्थस्य आचाराः भवन्ति। सन्यासी अपि अनारम्भो भवेत्, भिक्षार्थं ग्रामं ईयात्, अपि च नाभिवन्देत नाभिनन्देत मरणम् इत्यादि रूपः आचारः भवति। यथा उच्यते भगवता मनुना यत् नाभिनन्देत मरणं नाभिवन्देत जीवितं कालमेव प्रतीक्षेत निर्देशं भ्रूतको यथा। मानवस्य समग्र जीवनं प्रभावयति अयम् आचारः। उक्तञ्च भगवता मनुना चतुर्णामपि वर्णानाम् आचारश्चैव शाश्वतः इति। वस्तुतः आचारान् विच्युतः यः भवति स लोके पूजितो न भवति। आचारयुक्तश्च सर्वमेव सुखम् अश्नाति इति भारतीय धार्मिक परंपरायां प्रसिद्धिः वर्तते। महाभारतकारेण भगवता व्यासदेवेन सत्यम् एव उक्तम्, आचारहीनं न पुनन्ति वेदः यद्यप्यधीतः खलु षड्भिरङ्गैः छन्दांस्येन मृत्युकाले त्यजन्ति नीडं शकुन्ता इव जातपक्षः। अपि च भगवता मनुना सम्यक् प्रतिपादितं यत्
आचाराद् विच्युतो विप्रो न वेदफलम् अश्नुते आचारेण तु संयुक्तः संपूर्णफलभाग् भवेत् इति। भारतीय धार्मिक परंपरायाम् आचारः आयुः प्रजाः अक्षयधनं यत्र प्रापयति इति उच्यते तत्रैव आचारेण अलक्षणम् अपि नश्यति इत्यपि प्रतिपाद्यते। स च आचारः श्रुत्युक्तः स्मृत्युक्तश्च भवति। न केवलम् आचरणस्य अपि च श्रुतिस्मृतिमूलकस्य देशाचारस्य कुलाचारस्य अपि धार्मिकपरम्परायां महत्त्वपूर्णं स्थानं विद्यते। भगवता मनुना सर्वस्य तपसः मूलमेव आचारः इति स्वीकृतं। तन्मतानुसारम् एवम् आचारतो दृष्ट्वा धर्मस्य मुनयो गतिं सर्वस्य तपसो मूलम् आचारं जगृहुः परम् इति। आचारेषु पूजा, भक्तिः, आश्रमधर्मः, संस्कारः, वर्णधर्मः, वर्णाश्रमधर्मः प्रभृतयः अन्तर्भवन्ति। सामान्यधर्मस्य साधारणधर्मस्य वा अन्तर्भाव आचारे अपि दृश्यते। व्यवहारः धार्मिकपरम्परायां गुणधर्मेषु व्यवहारस्य अन्तर्भावो भवति। राजा राज्यशासनकाले प्रजासु संघटितानां विवादानां समाधानम् अवश्यमेव कुर्यात्, अन्यथा प्रजाः शान्तिपूर्णसहावस्थाने असमर्थाः भवेयुः। तदर्थमेव राजधर्मप्रसङ्गे व्यवहारदर्शनम् अवश्यमेव कर्तव्यमिति उच्यते। उक्तञ्च भगवता मनुना व्यवहारान् दिदृक्षुस्तु ब्राह्मणैः सह पार्थिव मन्त्रिभिश्चैव विनीतः प्रविशेत् सभाम् इति। व्यवहारदर्शने असमर्थे राजनि नियुक्तेन राजपुरुषेण प्राणविपाकेन वा व्यवहारदर्शनं कारयेत्। उक्तञ्च याज्ञवल्क्येन अपश्यता कार्यवशात् व्यवहारान् रूपेण तु सभ्यैः सह नियोक्तव्यो ब्राह्मणः सर्वधर्मवित् इति। व्यवहारोऽयं वि उपसर्गात् अवुपसर्गात् हृ धातोः घञ् प्रत्यये कृते निष्पद्यते। अस्य लक्षणं बहुभिः शास्त्रकारैः विभिन्नप्रकारेण उक्तम्। मिताक्षराकारस्य विज्ञानेश्वरस्य मतानुसारम् अन्यविरोधेन स्वात्मसम्बन्धितया कथनं नाम व्यवहारः। याज्ञवल्क्यमतानुसारं व्यवहारस्य लक्षणं यत् स्मृत्याचारव्यपेतेन मार्गेणाधर्षितः परैः आवेदयति चेद्राज्ञे व्यवहारपदं हि तत् इति। अपि च कात्यायनमतानुसारं व्यवहारस्य लक्षणं यथा विनानार्थे अवसन्देहे हरणं हार उच्यते, नानासन्देहहरणात् व्यवहार इति स्मृतः इति। अस्यैव व्यवहारस्य आङ्ग्लभाषायाम् अर्थः केस् इति भवति। विवादस्य कृते तत्समाधानाय च यः विधिः प्राचीनभारतीयधार्मिकपरम्परायाम् अपि च आधुनिकन्यायालयेषु व्यवह्रियते स एव विधिः व्यवहारदर्शनविधिः इति कथ्यते। व्यवहारस्य 18 भेदाः मनुना उक्ता। ते च ऋणादानं, निक्षेपः, अस्वामिविक्रयः, सम्भूय समुत्थानं, दत्तस्य नपाकर्म, वेतनस्य आदानं, संविद्व्यतिक्रमः, क्रयविक्रयानुशयः, स्वामिपालविवादः, सीमाविवादः, दण्डपारुष्यं, वाक्पारुष्यं, स्थेयं, साहसं, स्त्रीसंग्रहणं, स्त्रीपुंधर्मः, दायविभागः, द्यूतं, समाह्वयञ्च इति। एतेषां व्यवहारपदानां साध्यभेदेन व्यवहारभेदेन च शतमष्टोत्तरत्वं भवितुम् अर्हति इति नारदः कथयति। तन्मतानुसारं येषाम् एव प्रभेदो अन्य 32+100 क्रियाभेदान् मनुष्याणां शतशाखो निगद्यते। एतेषाम् एव विवादानां सम्यक् समाधानं राज्ञः कर्तव्यं भवति। स च विषयः राजधर्मे प्रामुख्येन विचार्यते। वस्तुतः राजा स्वसुखाय नैव जीवति, अपि च प्रजासुखे राज्ञः सुखं भवति। प्रजानाञ्च हिते हितं। राजा न केवलं प्रजाभ्यः करं गृह्णाति, अपि च प्रजानां धर्मादपि अंशभाक् भवति। तस्मात् राजा राज्यशासनाङ्गभूतत्वेन यत्र प्रजापालनं सम्यक् करोति
तत्रैव विवादानां समाधानम् अपि सम्यक् एव कुर्यात्। अस्मिन्नेव प्रसंगे याज्ञवल्क्यस्मृतेः टीकाकारः विज्ञानेश्वरः सम्यक् वक्ति अभिषेकादि गुणयुक्तस्य राज्ञः प्रजापालनं परमो धर्मः तच्च दुष्टनिग्रहम् अन्तरेण न संभवति दुष्टपरिज्ञानं च न व्यवहारदर्शनम् अन्तरेण न संभवति। तद्व्यवहारदर्शनम् अहरहः कर्तव्यम् इति उक्तं याज्ञवल्क्येन तद् यथा व्यवहारान् स्वयं पश्येत् सभ्यैः परिवृतः अन्वहम् इति। प्रायश्चित्तं षोडश विभक्तेषु स्मार्तधर्मेषु निमित्तधर्मो अन्यतमः। तत्र विहिताकरणप्रतिषिद्धसेवननिमित्तं प्रायश्चित्तम् इति मिताक्षराकारः विज्ञानेश्वरः कथयति। विहितं नाम श्रुतिस्मृतिविहितम् एव भवति, अर्थात् श्रुतिस्मृतिविहितानां कर्मणाम् अनुष्ठानं कर्तव्यं, निषिद्धानां च कर्मणाम् अनुष्ठानं न कर्तव्यं। तथैव भक्ष्याभक्ष्यनियमानुसारं विहितानाम् एव सेवनम्, अविहितानां च त्यागः कर्तव्यः। तत्र विहितानाम् अननुष्ठाने, अविहितानाम् अनुष्ठाने, निन्दितानां सेवने, प्रसक्तानां च त्यागेन पापं भवति। अतः पापात् विमुक्तये प्रायश्चित्तम् एव कर्तव्यम् इति प्राचीनशास्त्रीयपरम्परायां धार्मिकपरम्परायां च नियमो वर्तते। पापस्य द्विधं कर्म भवति, नरकोत्पादकं लोकसंव्यवहाररहितं च। अतः मानवः सामाजिकप्राणित्वेन लोके समाजे च मिलित्वा सर्वैः सह स्थातुम् इच्छति। पापकार्यानुष्ठानत्वात् लोकेषु सः निन्दितः भवति इति दृष्टफलं पापस्य, अदृष्टफलं च नरकोत्पादकत्वेन शास्त्रेषु निगद्यते। यथोच्यते भगवता याज्ञवल्क्येन विहितस्य अननुष्ठानात् निन्दितस्य च सेवनात् तस्मात् तेनेह कर्तव्यं प्रायश्चित्तं विशुद्धये। तदिदं प्रायश्चित्तं पापनाशकं कर्म इति टोडरानन्दे शूलपाणिना च उक्तमस्ति। प्रायश्चित्तं तावत् अंगिरसमतानुसारं यत् प्रायो नाम तपः प्रोक्तं चित्तं निश्चयः उच्यते तपो निश्चय संयोगात् प्रायश्चित्तम् इति स्मृतं। वस्तुतः पापं ज्ञानकृतम् अज्ञानकृतं च द्विविधं भवति। ज्ञानकृतस्य पापस्य कृते प्रायश्चित्तं भिन्नम्, अज्ञानकृतस्य पापस्य कृते प्रायश्चित्तं च भिन्नं वर्तते। चतुर्षु वर्णेषु ज्ञानिनाम् उच्चवर्णानां च कृते अधिकं प्रायश्चित्तं, नीचवर्णानाम् अज्ञानिनां च कृते न्यूनप्रायश्चित्तं शास्त्रेषु प्राचीनधार्मिकपरम्परायां च निर्दिष्टम् आसीत्। अस्मिन्नेव प्रसंगे महर्षि गौतमः एनःसु गुरुषु गुरुणि लघुषु लघुनि इति उक्त्वा अधिकस्य पापस्य कृते अधिकं प्रायश्चित्तं, न्यूनस्य पापस्य कृते न्यूनम् एव प्रायश्चित्तम् इति कथयति। तत्र पापस्य भेदः। पापानि बहुविधानि भवन्ति। तानि यथा महापातकानि, उपपातकानि, जातिभ्रंशकराणि, मलिनीकरणानि, अनुपातकानि, प्रकीर्णकानि, अपात्रीकरणानि, संकरीकरणानि। तत्र महापातकेषु ब्रह्महत्या, गोवधः, ब्राह्मणस्य पीडाक्रमः। तत्र अपराणि अपि प्रायश्चित्तानि सन्ति। ब्रह्महत्या, गोवधः, ब्राह्मणस्य पीडाकर्म, कृमिवधः, नास्तिकः, रहस्यप्रकाशकः, अप्रतिग्राह्यधनेभ्यः प्रतिग्रहो, गर्दभवधः, सुरापानं, परपत्नीगमनं, लसूनपुरुषादिघ्राणं, कीटवधः, मातृगमनं, वाणिज्यं, स्ववधः चेति। महापातकानि पञ्चमहापातकानि सन्ति। तानि ब्रह्महत्या, सुरापानं, स्थेयं, गुर्बङ्गनागमः, संसर्गश्च। उपपातकानि बहुविधानि सन्ति। तानि यथा गोवधः, परपत्नीगमनम्, आत्मविक्रयः, गुरुमातृपितृत्यागः, कन्यासन्दूषणम् इत्यादीनि। जातिभ्रंशकराणि ब्राह्मणस्य पीडाक्रिया, लशुनपुरुषादिघ्राणं, कुटिलत्वं, पुंसी च मुखादौ मैथुनम् इत्यादीनि। मलिनीकरणानि कृमिवधः, कीटवधः, मद्यानुगतभोजनं, फलस्तेयं, कुसुमस्तेयम् इत्यादीनि। अनुपातकानि नास्तिक्यं, मातृगमनं, पितृयोनिसम्बन्धागमनं, स्तेनकर्म इत्यादीनि।
प्रकीर्णकानि रहस्यप्रकाशकप्रभृतीनि अपात्रीकरणानि अप्रतिग्राह्यधनेभ्यः प्रतिग्रहः ब्राह्मणक्षत्रिययोः वणिक्कर्म द्विजानां शूद्रपरिचर्या असत्यभाषणं च संकरीकरणानि गर्धववधः स्ववधः उष्ट्रवधः मृगवधः मत्स्यवध इत्यादीनि। अतः पापस्य दूरीकरणार्थं प्रायश्चित्तकरणे च यथा पापकर्तुः लोकसंव्यवहारत्वं जायते तथैव आत्मिकीं शान्तिरपि स लभते इति। तस्माद् हेतौ भारतीयधार्मिकपरम्परायां प्रायश्चित्तं प्रमुखं स्थानं भजते। आचारेषु संस्कारः। आचाराङ्गत्वेन धार्मिकपरम्परायां बहवः विषयाः अन्तर्भवन्ति। ते यथा आह्निककर्म, पूजा, भक्तिः, स्वगृह्योक्तधर्मपालनं, वर्णधर्मपालनं, आश्रमधर्मपालनं, वर्णाश्रमधर्मपालनं, अतिथिसेवा, श्राद्धं, दानं, साधारणधर्माणां पालनं चेति। सत्स्वपि एतेषु आचारान्तर्भुक्तेषु संस्काराः महत्त्वपूर्णं स्थानं गृह्णन्ति। संस्काराणां वैयक्तिकं, पारिवारिकं, सामाजिकक्षेत्रेषु च गौरवपूर्णं स्थानं भूमिका च अद्यापि वर्तते। संस्कारशब्दस्य अर्थः, व्युत्पत्तिः, लक्षणानि च। संस्कारेण मनुष्यः संस्कृतो भवति। मनुष्यस्य समग्रजीवनम् अभिव्याप्य संस्काराः प्रवर्तिताः सन्ति। संस्काराणाम् अनुष्ठानेन मनसि पवित्रताभावः जायते। यथा दूषितजलस्य संस्कारेण परिष्करणेन वा तस्य विनियोगः सर्वत्र कर्तुं शक्यते, तथैव संस्काराणाम् अनुष्ठानेन सर्वकर्मसु मनुष्यः अर्हः भवति। अतः योग्यस्य पदार्थस्य योग्यतापादनं नाम संस्कारः। विभिन्नेषु कोशग्रन्थेषु संस्कारस्य बहवः अर्थाः प्रतिपादिताः सन्ति। वैदिकसाहित्यात् आधुनिकसाहित्यपर्यन्तं सर्वत्र संस्कारशब्दस्य चर्चा दृश्यते। संस्कारः मेदिनीकारमतानुसारं प्रतिपन्नो अनुभवः मानसकर्म वेति। नैयायिकानां मतानुसारं संस्कारः गुणविशेषः। स पुनः तेषां मतानुसारं त्रिविधो भवति, यथा वेगाख्यः, स्थितिस्थापनाख्यः, भावनाख्यश्चेति। संस्कारस्य लक्षणविषये शास्त्रकाराः विभिन्नानि मतानि पोषयन्ति। तेषु mateषु कानिचन उदाह्रियन्ते। सर्वादौ वीरमित्रोदये उक्तम् अस्ति, आत्मशरीरान्यतरनिष्ठो विहितक्रियाजन्यो अतिशयविशेषः संस्कारः। तर्कसंग्रहे स्मृतिसंस्कारजन्यम् एव संस्कारः इति। धर्मशास्त्रे व्यक्तेः अन्तःकरणे सामाजिकदायित्वबोधस्य परिचायकः संस्कारः इति कथ्यते। यद्वास्तु संस्कारैः मनुष्यस्य यत्र शारीरकाः, मातृगताः, पितृगताश्च दोषाः दूरीभवन्ति, तथैव सामाजिकजीवने च सः योग्यो भवति। प्रसङ्गेऽस्मिन् पराशरेण सम्यक् उक्तं यत् चित्रकर्म यथानेकैः अङ्गैः उन्मील्यते शनैः ब्राह्मण्यम् अपि तद्बद्धि संस्कारैर्मन्त्रपूर्वकैः। अर्थात् यः व्यक्तिः नीतिसम्पन्नः स एव चतुर्वर्गपुरुषाणां प्राप्तिः सम्यक् कर्तुं शक्नोति। धार्मिकक्रियासु, विद्याध्ययनादिषु च स योग्यो भवति। अवाञ्छितप्रभावाणां च निराकरणाय संस्काराः वस्तुतः अनुष्ठीयन्ते। सर्वोपरि अभीष्टप्रभावानाम् आमन्त्रणम् एव संस्काराणां परमम् उद्देश्यं भवति। विभिन्नेषु शास्त्रेषु संस्काराः। भारतीयधार्मिकपरम्परा वस्तुतः वेदादेव आरभते, यतो हि वेदः निःश्रेयसपरः इति उच्यते। वैदिकसाहित्ये ऋग्वेदे, अथर्ववेदे, काठके, तैत्तिरीयसंहितायां, सामवेदे, अथर्ववेदसंहितायां, शुक्लयजुर्वेद माध्यन्दिनसंहितायां, सांख्यायनब्राह्मणे, ऐतरेयब्राह्मणे च संस्काराः वर्णिताः सन्ति। ऋग्वेदे उच्यते, सौग्रः सन्ननिष्ठूतः स्थिरो रणाय संस्कृतः यदि स्तोतुर्मघवा शृणुबद्धवं नेन्द्रो योऽसत्यागतं। तथैव ऐतरेयब्राह्मणे श्रूयते यत् पाङ्क्तो अयं पुरुषः पञ्चधा विहितो लोमानि त्वङ्मांसम् अस्ति मज्जा स यावान् एव पुरुषस्तावन्तं
यजमान संस्कृत्याग्नौ देवयोन्यां जुहोति अग्निर्वै देवयोनिः स्वग्निर्देवयोन्यः संभूय हिरण्यशरीर ऊर्ध्वः स्वर्गलोकम् एति। एवमेव प्रकारेण वेदेषु विविधेषु स्थलेषु संस्काराः वर्णिताः सन्ति। गृह्यसूत्रेषु अपि संस्काराणां चर्चा दृश्यते। न केवलं गृह्यसूत्रेषु अपि च अन्येषु अपि शास्त्रेषु संस्काराः विविच्यन्ते। मीमांसकानां मतानुसारं प्रोक्षणादिजन्य संस्कारो यज्ञाङ्गपुरुडासेषु इति द्रव्यधर्मः। स्नानाचमनादिजन्यः संस्कारः देहे उत्पद्यमानानि तदभिधानानि जीवः कल्प्यते इति तत्रैव कथ्यते। तर्कभाषायां संस्कार व्यवहारासाधारणं करणं संस्कारः। संस्कारस्त्रिविधो वेगो भावना स्थितिस्थापकञ्च। रघुवंशे निसर्ग संस्कार विनीत इत्येतौ नृपेण चक्रे युवराज शब्दभाक् कुमार संभवे संस्कारवत्येव गिरा मनीषी तथा सपूतश्च विभूषितश्च। पुनश्च रघुवंशे प्रयुक्त संस्कारैवाधिकं बभौ शाकुन्तले स्वभावसुन्दरं वस्तु न संस्कारम् अपेक्षते हितोपदेशे यन्नवे भाजने लग्नः संस्कारो नान्यथा भवेत्। तर्कसंग्रहे संस्कारजन्यं ज्ञानं स्मृतिः मनुस्मृतौ कार्यः शरीर संस्कारः पावनः प्रत्यचेह च। रघुवंशे फलानुमेयाः प्रारंभा संस्काराः प्राक्तना इव। वीरमित्रोदये आत्मशरीरान्यतरनिष्ठो विहितक्रियाजन्यो अतिशय विशेषः संस्कारः। वस्तुतः संस्काराणाम् अभिप्रायः शुद्धीकरणं धार्मिकक्रियाणां व्यक्तेः दैहिक मानसिक बौद्धिक परिष्काराणाम् अनुष्ठानं च। अनेन व्यक्तिः समाजे पूर्ण विकसित सदस्यरूपेण परिचितो भवति। किन्तु हिंदू संस्कारे बहूनि प्रारंभिक विचार धार्मिक विधिविधान सहायक नियमानुष्ठानानि च समाविष्टानि सन्ति। अस्य उद्देश्यं केवलं औपचारिक दैहिक संस्कारेषु सीमितो न भूत्वा संस्कारीय व्यक्तेः संपूर्ण व्यक्तित्वस्य पूर्णता प्राप्तिरेव। वस्तुतः सर्वविध संस्कारैः संस्कृतस्य व्यक्तेः विलक्षणीयता च अवर्णनीया परिलक्ष्यते। संस्कारस्य वर्गीकरणं विभागश्च। संस्काराः भारतीय परंपरायां बहवः सन्ति। ते सर्वे संस्काराः मुख्यतया त्रिभिः वर्गैः विभक्तुं शक्यन्ते। ते यथा गर्भसंस्काराः जन्मोत्तर संस्काराः अन्त्येष्टि संस्काराश्चेति। मुख्यतया संस्काराणां वर्गेषु विभक्तिकरणात् प्राक् विभिन्न शास्त्रकाराणां मतानुसारं संस्काराणां संख्याविषये विचारः क्रियते। गृह्यसूत्रकारैः पंचसंस्काराणां वाक्संस्काराणां च उल्लेखः क्रियते। तत्र अनुष्ठानेषु स्थानमार्जनं सेचनं शुद्धिः आहवनीय सामग्री संग्रहणं प्रस्तुतिश्च इत्येते विषयाः अन्तर्भवन्ति। एतत् सर्वं गृह्य विधिविधानानां वर्गीकरणे यज्ञानां नामान्तर्गतं भवति। साधारणतः गृह्यसूत्रेषु विवाहात् आरभ्य संस्काराः विविच्यन्ते। गृह्यसूत्रेषु अपि वर्णितेषु संस्कारेषु तारतम्यम् अपि दृश्यते। खादिरगृह्यसूत्रे 16 संस्काराः वर्णिताः सन्ति। गोभिलगृह्यसूत्रे 21, आश्वलायन गृह्यसूत्रे 25, पारस्कर गृह्यसूत्रे 13, वराह गृह्यसूत्रे 13, वैखानस गृह्यसूत्रे 18 संख्याकानां संस्काराणां वर्णनाः दृश्यन्ते। अतः परं धर्मसूत्रकारेषु गौतमः 40 संस्काराणां वर्णनं करोति। एतदतिरिक्तम् 8 आत्मगुणा अपि तत्रैव वर्णिताः सन्ति। येषां विषये अग्रे चर्चा करिष्यते। बौधायन धर्मसूत्रे 4, आपस्तम्भ धर्मसूत्रे च 7 संस्काराः वर्णिताः सन्ति। तथैव सुमन्तु मतानुसारं 12 संस्काराः वर्णिताः वर्तन्ते। हारित मतानुसारं संस्काराः द्विविधाः ब्राह्म दैवश्च। गर्भाधानादि स्मार्तो ब्राह्म संस्कारः। पाकयज्ञ हविर्यज्ञ सोमयाग अग्निष्टोमादयः दैव संस्काराः। तत्र ब्राह्म 16 संस्काराः भवन्ति। जातुकर्ण्यश्च 16 संस्कारान् स्वीकरोति। अंगीरा 25 संस्कारान् वर्णयति। स्मृतिकारेषु आदौ
भगवता मनुना त्रयोदश संस्काराः स्वीकृताः। याज्ञवल्क्यस्मृतौ 12 संस्काराः, व्यासस्मृतौ 16, विष्णुस्मृतौ 15 संस्काराः विचारिताः सन्ति। एवमेव प्रकारेण धार्मिक परम्परायां निबंधकारैरपि संस्काराणां चर्चा विहिता। महामहोपाध्याय मित्रमिश्र विरचिते संस्कार प्रकाशे 41 संस्काराणां चर्चा दृश्यते। संस्कार दीपके 21, कमलाकर भट्ट विरचिते निर्णय सिंधौ 24, देवण भट्ट विरचित स्मृति चंद्रिकायां 13, नीलकंठ भट्ट कृत संस्कार मयूखे 19, पुरोहित कर्मकांडे च 13 संस्काराः वर्णिताः सन्ति। सत्स्वपि एतेषु विभागेषु व्यासकृत 16 संस्काराणां चर्चा प्राचीनकालात् एतावत् पर्यन्तं वर्तते। सर्वैश्च एते संस्काराः गृह्यन्ते इति संस्काराणाम् एतेषां महत्त्वपूर्णं गौरवं भवति। ते च संस्काराः यथा गर्भाधानं, पुंसवनं, सीमन्तोन्नयनं, जातकर्म, नामकरणं, निष्क्रमणं, अन्नप्राशनं, वपनक्रिया, कर्णवेधः, व्रतादेशः, वेदारम्भः, केशान्तः, समावर्तनं, विवाहः, विवाहाग्निपरिग्रहः, त्रेताग्निसंग्रहश्चेति। एतेषु अन्त्येष्टि संस्कारः नान्तर्भवति, परन्तु जातुकर्ण्यमतानुसारं 16 संस्काराणां या वर्णना विद्यते तत्र अन्त्यकर्मणः स्थानम् अस्ति। तद् यथा आधान, पुंसवन, सीमन्त, जात, नामान्न, चौलकः, मौञ्जी, व्रतानि, गोदान, समावर्त, विवाहकः। अन्त्यं चैतानि कर्माणि प्रोच्यन्ते 16 तु शूद्राणां चैव भवति विवाहश्चान्त्यकर्म च। एतेषु गर्भाधानं, पुंसवनं, सीमन्तोन्नयनं च इति एते त्रयः संस्काराः गर्भावस्थायाम् एव भवन्ति। पुनश्च सर्वेषु गर्भेषु एतेषां संस्काराणाम् अनुष्ठानं न भवति, यतोहि प्रथमगर्भे एकवारम् एव पुंसवन सीमन्तोन्नयनाख्यौ 2 गर्भसंस्कारौ भवतः। यथा कथयति देवलः, सकृच्च संस्कृता नारी सर्वगर्भेषु संस्कृता, यं यं गर्भं प्रसूयेत स सर्वसंस्कृतो भवेत् इति। जातकर्म संस्कारः शिशोः जन्मान्तरमेव अनुष्ठीयते। जन्मनः 10मे दिने उत्थापनविधिः, 11 दिवसे च नामकरणं कर्तुं शक्यते। ततः परं कर्णवेध संस्कारः बौधायन गृह्यसूत्रानुसारं 7मे 8मे वा मासे विधीयते। बृहस्पतिमतानुसारं च संस्कारोऽयं 7मे 10मे वा मासि अनुष्ठीयते। शिशोः 4थे मासि अन्नप्राशनं भवति। मानवगृह्यसूत्रानुसारं 5मे 6 वा मासि, काठकगृह्यसूत्रानुसारं शिशोः दन्तजननानन्तरम् अन्नप्राशनं विधेयम्। मनुमतानुसारं शिशोः तृतीये 1मे वा वर्षे, शङ्खलिखितमतानुसारं 5मे वर्षे चूडाकरणसंस्कारः कार्यः। शिशोः 5मे वर्षे वेदारंभ संस्कारः भवति। गर्भतः आरभ्य, जन्मतः आरभ्य वा यथाक्रमेण 8मे, 11, 12 वर्षेषु च यथाक्रमेण ब्राह्मण क्षत्रिय विषाम् उपनयन कालो भवति। एतेषाम् एव उपनयनस्य परमावधिकालः यथाक्रमेण 16, 22, 24 च वर्षाणि भवन्ति। उपनयनानन्तरम् एते ब्राह्मण क्षत्रिय वैश्याश्च वेदाध्ययने अधिकारिणः भवन्ति। वेदाध्ययनानन्तरं गुरुगृहात् स्वगृहं प्रति प्रत्यावर्तनमेव समावर्तनं भवति। समावर्तनं कृत्वा गृहस्थधर्मे आत्मानं प्रवेशयितुं कुलानुसारं धर्मानुसारं च यथा योग्यां कन्यां पत्नीरूपेण स्वीकुर्यात् पुरुषः। अयमेव संस्कारः विवाह संस्कारः। अस्मिन् संस्कार विषये अस्य भेद विषये च बह्व्यः चर्चाः भारतीय धार्मिक परम्परायां दृश्यन्ते। एतेषां सर्वेषां संस्काराणाम् अन्तिम संस्कारो भवति अन्त्येष्टिः। अनेन संस्कारेण मानव शरीरस्य समाप्तिर्भवति। अस्मात् संसारात् प्रस्थानानन्तरं परलोकगतिं सम्यक् विचिन्त्य संस्कारो क्रियते। मृत्युकाले मृत व्यक्तेः शारीरिक कष्टं वीक्ष्य पुत्रादयः कानिचन विधिविधानानि अनुतिष्ठन्ति। एवमेव प्रकारेण संस्काराः
अनुष्ठीयन्ते। सम्प्रति संस्काराणां किं फलम् इति विविच्यते। संस्काराणाम् एतेषां किं फलम् इति विचिकित्सायाम् अस्माभिः त्रिभिः चतुर्भिः भाबिन्दुभिः अस्य चर्चां कर्तुं शक्यते। प्रथम अशुभ प्रभावानां विनाशः, द्वितीयम् अभीष्ट प्रभावानां प्राप्तिः, तृतीयः नैतिक उद्देश्यानां पूर्तिः, चतुर्थः सांस्कृतिक उद्देश्यानां सामाजिक उद्देश्यानां च संपूर्तिः, पंचमः नैतिकतायाः विकासः, षष्ठः व्यक्तित्वस्य विकासः, सप्तमः आध्यात्मिक जीवनस्य अभ्युन्नतिः चेति। सर्वेषाम् एतेषां विषयाणां समाकलनेन वस्तुतः वयम् इदं वक्तुं शक्ष्मः यत् संस्कारेण पात्रत्वमेव अवाप्यते पुरुषः, पात्रत्वञ्च विद्याभिरवाप्यते। वस्तुतः अमृतत्वं प्रापयति। तेन यथोच्यते यजुर्वेदे विद्याञ्चाविद्याञ्च यस्तद्वेदोभयं सः अविद्यया मृत्युं तीर्त्वा विद्ययामृतम् अश्नुते इति। अपि च गार्भैर्होमैर्जातकर्म चौडमौञ्जी निबन्धनैः वैजिकं गार्भिकं चैनो द्विजानम् अपमृज्यते इति। अपि च याज्ञवल्क्येन एवं येनः समं यान्ति बीजगर्भसमुद्भवम् इति उक्त्वा मातृगतानि पितृगतानि च एनांसि नश्यन्ति इति संस्काराणाम् इदं फलम् इति उच्यते। आत्मगुणः तेषां फलं च। गौतमधर्मसूत्रे 40 संस्काराणां विचारं कृत्वा 8 आत्मगुणाः विचार्यन्ते। ते च आत्मगुणाः दया, क्षान्ति, अनसूया, शौच, अनायास, मंगल, अकार्पण्यस्पृहश्चेति उक्तं। तत्रैव गौतमेन दया सर्वभूतेषु, क्षान्तिरनसूयो, शौचम् अनायासो, मंगलम् अकार्पण्यम् अस्पृहेति। एते दयाद्यः आत्मगुणाः क्रमशः वर्ण्यन्ते। दया आत्मवत् सर्वभूतेषु यद्धिताय शिवाय च वर्तते सततं हृष्टः कृत्स्ना ह्येषा दया स्मृता। क्षान्तिः आकृष्टो अभिहतो वापि न क्रोशेन्न च ताडयेत्, अदृष्टो वाङ्मनः कायैः सा तितिक्षा क्षमा स्मृता। अनसूया यो धर्मम् अर्थं कामं च लभते मोक्षमेव च न दुष्यात् तं सदा प्राज्ञः सा अनसूया स्मृता बुधैः। शौचं द्रव्यशौचं मनःशौचं वाचिकं कायिकं तथा शौचं चतुर्विधं प्रोक्तं ऋषिभिस्तत्त्वदर्शिभिः। अनायास यदारम्भे भवेत् पीडा नित्यम् अत्यन्तम् आत्मनः तद्वर्जयेत् धर्म्यमपि स्वनायासः प्रकीर्तितः। मङ्गलं प्रशस्ताचरणं नित्यम् अप्रशस्तविवर्जनम् एतद्धि मङ्गलं प्रोक्तं मुनिभिस्तत्त्वदर्शिभिः। कार्पण्यम् आपद्यपि च कष्टायां भवेद्दीनो न कस्यचित् संविभागरुचिश्च स्यात् तद् अकार्पण्यम् उच्यते। अस्पृहा विवर्जयेद् असन्तोषं विषयेषु सदा नरः परद्रव्याभिलाषं च सा स्पृहा कथ्यते बुधः। आत्मगुणानाम् एतेषां पालनं नैव कृत्वा कश्चिदपि संस्काराणां फलं प्राप्तुं नैव शक्नोति। विषयेऽस्मिन् भगवता गौतमेन उच्यते यत् यस्यैते 40 संस्कारा न चाष्टात्मगुणः न स ब्रह्मणः सायुज्यं सालोक्यं गच्छति। यस्य तु खलु संस्काराणाम् एकदेशोऽपि 8 आत्मगुणा अथ स ब्रह्मणः सायुज्यं सालोक्यं च गच्छति। अतः यथाक्रमेण शङ्खलिखितौ कथयतः यत् संस्कारैः संस्कृतः पूर्वैः उत्तरम् अनुसंस्कृतः नित्यम् 8 गुणैर्युक्तो ब्राह्मणो ब्रह्मलौकिकः ब्राह्मं पदम् अवाप्नोति यस्मान्न च्यवते पुनः। धार्मिक परंपरायां भारतवर्षे आचार व्यवहार प्रायश्चित्तानि भारतीय धार्मिक जीवनं सामग्रिक रूपेण प्रभावयन्ति। एतेषु आचारेषु संस्कारः महत्वपूर्णं स्थानं धत्ते। संस्कारः बहुविधाः भवन्ति। संस्कारैः मानव जीवनस्य चरमोत्कर्षं साध्यते। मानवश्च सुनागरिकरूपेण प्रसिद्धिं लभते। संस्काराणाम् एतेषां विचारः अत्र सम्यक् जातः।
एभिः संस्कारैः सह अष्टावपि आत्मगुणाः प्रामुख्यं भजन्ते। न केवलं संस्कारेण अपि च अष्टाभिः आत्मगुणैः मनुष्यः आत्मोन्नतिर्विदधाति इति एते विषयाः अत्र सम्यक् प्रतिपादिताः सन्ति। धन्यवादः।